इदं आकाशवाण्याः दिल्ली केन्द्रमस्ति। साम्प्रतं प्रस्तूयते संस्कृतवार्ता। अस्याः विषयोस्ति संस्कृत एवं विज्ञान का अंतः संबंध इति। वार्ताकारोस्ति डॉक्टर पंकज कुमार मिश्रः। भाषा ज्ञान प्रवाहिका भवति, ज्ञान संरक्षिका भवति। मानव मनसि यद् यद् विशिष्टं ज्ञानं प्रादुर्भवति, नूतनं विश्लेषणं विस्फुरति, विकासं च प्राप्नोति, तेषां तेषां सर्वेषां ज्ञानानां संरक्षणं संपोषणं संवर्धनं च भाषया एव क्रियते। संस्कृतं नैव खलु एतस्मात् भिन्नं। संस्कृतं हि दिव्या वाणी, यथा दण्डिना समुद्घोषितं यत् संस्कृतं नाम दैवी वागन वाख्याता महर्षिभिः। अस्याः संस्कृत भाषायाः वैशिष्ट्यमेव ज्ञान विज्ञानम्। अस्याः भाषायाः विज्ञानेन साकं विज्ञानस्य च संस्कृत भाषया साकं अन्योन्य सम्बन्धः वर्तते। यथा अग्निं विना धूमस्य नैवास्तित्वं, तथैव संस्कृतं विना विज्ञानस्य किमस्तित्वम्। वयं सर्वे जानीमः यद् विज्ञानस्य साहाय्येन मनुष्यः संसारस्य महत्तमम् उपयोगमुपभोगं च कर्तुं समर्थो भवति। मानव संस्कृतेरादिकालादेव नित्यमेतेषां प्रगत्या सह मानवस्य भोगविलासादीनां परिधिः सुविस्तृतौ भूत्। उपभोगपरिधौ वस्तूनां भोज्यत्वमभोज्यत्वं वा ज्ञातुमेव प्रथमं आयुर्वेद विज्ञानस्य समारंभः संभावनीयः। उपयोगी वस्तूनां वैपुल्यं विधातुमेव कृषि विज्ञानस्य विकासः कृतः। गृह रचना प्रसाधन कर्मादिमधिकृत्य साधारणतो गणितस्य सविशेषं ज्यामितेः प्रयोगः समुद्भावितः। मानवकृतिषु सरलतया तस्याः नियोजनं कर्तुमपि गणितस्यापेक्षासीत्। आयुर्वेदस्य कृषिविज्ञानस्य च सम्यक् प्रगतये वनस्पतिशास्त्रस्य भौतिकशास्त्रस्य रसायनशास्त्रस्य भूततत्त्वविद्यायाश्च विकासः अपेक्षित एव। पुरा दिनस्य मासस्य ऋतोः ग्रहनक्षत्रादीनां च प्रवृत्तिं ज्ञातुमेव ज्योतिषस्याध्ययनं प्रारभ्यत। एतेषां विज्ञानानां वैज्ञानिकचिन्तनानां च समुच्चय एव संस्कृतम्। एतस्य साक्षिभूताः संस्कृतशास्त्राणि संस्कृतसाहित्यानि च। वैदिकयुगे प्रारम्भत एव वर्षस्य वर्षे द्वादशचन्द्रमासस्य प्रतित्रिवर्षमधिकमासस्य प्रकल्पनमासीत्। तत्र द्विमासात्मकानां ऋतूनां परिगणनं बभूव। तथा हि मधुश्च माधवश्च वासन्तिकौ ऋतु, शुक्रश्च शुचिश्च ग्रैष्मो ऋतु, नभस्यश्च वार्षिकौ ऋतु, ईशश्चोर्जस्व शारदौ ऋतु, सहस्यश्च हैमन्तिकौ ऋतु, तपस्यश्च शैशिरो ऋतु। सूर्यस्योत्तरायणा दक्षिणायना च गतिः समाज्ञाता आसीत्। सप्तविंशति नक्षत्राणां विवेचनं वैदिक सूक्तेषु दृश्यते। प्रागैतिहासिक काले सिंधु सभ्यता युगे श्रृंगचूर्ण शिला जतुरक्षा करंडादीनां प्रयोगेण चिकित्सा कृता। वैदिक साहित्यस्योल्लेखैस्तदानीन्तनायुर्वेद विज्ञानस्य प्रगतिः परिचीयते। प्रथमं तावत् सर्वेषां महर्षीणां चिरजीवनस्याकांक्षा अत्युत्कटा प्रतिभाति। अश्वि द्वय वरुण रुद्रादयो बहवो देवाः वैद्याः आसन्। अश्वि द्वयस्य नेत्र चिकित्साः अस्थि संयोजन कर्म च प्रसिद्धे। वरुणस्य औषधालयो विशाल आसीत्, तत्र सहस्र भेषजो अविद्यन्त। ऋग्वेद युगे जल चिकित्सायाः सूर्य रश्मि चिकित्सायाश्च प्रचार आसीत्। बहुविधा औषधयस्तदा समाज्ञाता बभूवुः। यथा याः फलिनी नीर्या अफला अपुष्पा याश्च पुष्पिणीः बृहस्पति प्रसूतास्ता नो मुञ्चत्वं हसः। अथर्ववेदानुसारं विविध रोगाणां लक्षण निदान चिकित्सादीनां विवेचनं सूक्ष्म रूपेण कृतं। विभिन्न रोगाणां निवारणाय विविध द्रव्याणां उपयोगः अक्रियत। तथा हि कुष्ठेन तक्म ज्वरनाशनं, नितन्ति प्रयोगेण केशवर्धनं, रजनी प्रयोगेण कुष्ठस्य निदानं कृतं। चरक संहितायाम् अग्निवेशस्य कर्तृत्वं विशिष्टमेव प्रथितं। तथैव तत्रत्ये सूत्रस्थाने औषध पथ्य वैद्य कर्तव्यादीनां वर्णनं, निदानस्थाने ज्वर रक्तस्राव कुष्ठक्षयादीनां विवेचनं, विमानस्थाने रोगाणां परीक्षणं, तेषां कृते औषधि विज्ञानं, शरीरस्थाने शरीररचना विज्ञानं,
विज्ञानम् इंद्रियस्थाने इंद्रियानां विकृतेह विवेचनम् वाणी विकार शक्ति छायादीनाम् उल्लेखश्च चिकित्सास्थाने रोगाणां निदानम् स्वास्थ्य संवर्धनम् दीर्घजीवनोपायाः वात रोग ज्वरादीनां विश्लेषणं च कल्पस्थाने शरीर शोधनेन रोग निवारणं सिद्धिस्थाने विषम रोगस्य चिकित्सायै भैषज्ञस्यान्तःक्षेपनं च व्याख्यातानि। उपर्युक्त युगे आयुर्वेद विज्ञानस्य प्रकाम प्रगतिरासीदिति तदानीन्तन साहित्योल्लेखैः प्रमाणितम्। तथा हि पशूनामपि शरीराङ्गानां कृन्तने सति चर्म चर्मणा सह मांसं मांसेन सह स्नायुः स्नायुना सहायोज्यत पक्षे चिकित्सापि प्रचलिता आसीत्। उपनिषद् युगे देवविद्यायाः नक्षत्रविद्यायाश्च अध्ययनं कृतं, ते भौतिकविज्ञानस्य परिधौ समन्विते। दर्शनशास्त्रे पञ्चतत्त्वानां वैज्ञानिकानुशीलनं कृतं, तेषां प्राथमिकस्वरूपम् अणुपरमाणुतः सिद्धमिति पर्यालोचितं। कणादाचार्यस्य वैशेषिकदर्शने गुरुत्वसिद्धान्त गतिसिद्धान्त प्रकाशविकरणसिद्धान्त प्रभृतीनाम् आधुनिकभौतिकसिद्धान्तानां प्रवर्तनं प्राप्स्यते। रसायनविज्ञानस्य व्यावहारिकस्वरूपं सर्वप्रथमं कौटिल्यस्यार्थशास्त्रे व्याख्यातम्। अर्थशास्त्रस्य उपनिषदिकप्रकरणे विषस्योपकल्पनं बहुविधसामग्रीणां संयोजनेन प्रदर्शितम्। अर्थशास्त्रस्य प्रलम्भप्रकरणे बुभुक्षानिवारणस्य द्रव्यस्योपकल्पनं निदर्शितम्। शिरीषोदुम्बरशमीचूर्णसर्पिशासंहृत्यार्धमासिकः क्षुद्योगः रसायनदृष्ट्या महत्त्वपूर्णमुपकल्पनमङ्गारस्योपरि गमनाय निदर्शितम्। तथा हि पारिभद्रकप्रतिबलावञ्जुलवज्रकदलीमूलकल्केन मण्डूकवसादिग्धेन तैलेन अभ्यक्तपादः अङ्गारेषु गच्छति। भारतीया विमानं रचितवन्तो नवेति संदिग्धोऽयं विषयः। साहित्यिक प्रमाणे विधान रचना प्रमाणित इव वर्तते। रामायणानुसारं रावणस्य राजधान्यां बहवो विमानाः आसन्। पुष्पक विमानस्य कथा सुविदित इव। महाभारतानुसारं देवानां विमानाः विश्वकर्मणा रचिताः। अपरं च शिशुपालस्य भ्राता शाल्वः सौम विमानं युद्धार्थं प्रयुक्तवान्। कालिदासीये रघुवंशे अभिज्ञानशाकुन्तले च विमानयात्रा वर्णनं वास्तविकं प्रतिभासते। विमान रचना विधिः समरांगण सूत्रे वर्तते। भरद्वाजेन रचिते वैमानिक शास्त्रे विमान रचना रीतिर वर्तते। नवीन प्रस्तर युगादेव स्वर्णादि धातवः उपायुज्यन्त। तत्र भूगर्भात सिंधुगर्भात पर्वत शिखरात च बहुमूल्य रत्न मौक्तिक माणिक्यादीनि समाह्रियन्त। रत्न परीक्षा प्रकरणमर्थ शास्त्रे बृहत् संहितायां च महत्वपूर्णमेव। धातु विज्ञानस्य चर्मोत्कर्षे दिल्ली नगरस्य गुप्त युगस्य लौ स्तंभे वर्तते। अधुनापि तस्मिन् स्तंभे कश्चित् विकारो नैव परिलक्ष्यते। तस्य स्तंभस्य निर्माणमपि किमपि विस्मयकरं कौशलं प्रकटयति। ऋग्वेदानुसारं यन्त्रप्रयोगस्य प्रचलनमासीत्। तद्यथा सविता यन्त्रैः पृथिवी मरम्नात्। अथर्ववेदानुसारं कृत्या यंत्र प्रवर्तितासीत् इति प्रतिभाति। मूर्तिमयीसा स्वयमेव चलितुं समर्था बभूव। परवर्ति युगे रामायणानुसारं रामसेतुः रचना तन्त्रोद्धृताभिः शिलाभिः कृता। महाभारत युगे युद्धोपयोगि यंत्र सूत्रं विरचितं। दुर्गेषु यंत्राणि युद्धार्थं न्यस्तानि। गीतायाः श्लोकः यन्त्रस्य परिचालनशक्ति निस्सन्देहमेव प्रमाणीकरोति। तद्यथा ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया। किं बहुना संस्कृतस्य विषये संस्कृतस्य विज्ञानेन साकम् अन्तः सम्बन्ध विषये इदमेव अलं यत् अपूर्वः कोऽपि कोशोऽयं विद्यते तव भारती। जय भारतम्, जयतु भारतम्, जयतु संस्कृतम्। साम्प्रतं संस्कृतवार्तां भवन्तः भवत्यश्च शृण्वन्ति स्म, यस्याः विषय आसीत् संस्कृत एवं विज्ञान का अन्तः सम्बन्ध इति। वार्ताकारः आसीत् डॉक्टर पंकज कुमार मिश्रः। अनेनैव साकं कार्यक्रमोऽयं सम्पन्नतां याति। नमस्कारः।